क्षणमेकम्। प्रारम्भं कुर्मः। श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्र श्रवणालसानां बोधाय कुरुवे कमपि प्रबन्धम्। श्रीगुरुभ्यो नमः। गतपाठे अस्माभिः अध्यासस्य क्रमः दृष्टः, केन क्रमेण अध्यासः भवति इति दृष्टः। ततः अनन्तरं कुत्र कस्य अध्यासः भवति इत्यादिकं दृष्टम्। आत्मनि अनात्मनः अध्यासः, विपरीतक्रमेण च अध्यासः इति एतत् निरूपितम्। ततः अनन्तरं कर्तृत्वादि अध्यासानां प्रवाह अनादित्वं प्रतिपादितम्। अविद्याध्यासः एकः एव स्वरूपतः अनादिः इति च प्रतिपादितम्। पश्चात् सूत्र वाक्यम् आदाय विचारः कृतः। स्मृतिरूपः परत्र पूर्वदृष्टावभासः अध्यासः इति लिखितमस्ति। तत्र स्मृतिरूपत्वम् इति कथनं कृतम् अस्ति। तत्र संस्कारजन्यत्वं विवक्षितं। यदि अनादि अविद्याध्यासः तर्हि कथं स्मृतिरूपत्वम् इति। ततः अनन्तरं तत् समाधानं सर्वं जातं। पश्चात् सत्यानृते मिथुनीकृत्य इति कथनबलात् सत्यानृत संभेदावभासः एव अध्यासः। इदं कार्याध्यासे कारणाध्यासे च लक्षणं समन्वेति इति च प्रतिपादितम्। अध्यासस्य प्रयोजनम् इतः परं निरूपणीयमस्ति। अध्यासः निरूपितः। एतेन अध्यासेन फलं किं सिद्ध्यति इति विचारः इतः परम् आरभ्यते। एकः एव आत्मा इति अद्वैत वेदान्तस्य परमः सिद्धान्तः अस्ति। एवम् अस्ति चेदपि जीवः ईश्वरः इत्यादिकम् अस्माभिः व्यवह्रियमाणं दृश्यते। तत् कथम् इति चेत् अध्यासबलात् भवति। अध्यासः अस्ति, अध्यासबलात् एव जीवः ईश्वरः इत्यादि व्यवस्था भवति। जीवेश्वर व्यवस्थायाम् अनेके आचार्याः अनेकान् पक्षान् उपपादितवन्तः सन्ति। तत्र प्राधान्येन बिम्ब प्रतिबिम्बवादं केचन निरूपयन्ति, अवच्छेदवादं केचन निरूपयन्ति। तद्विहाय एकजीववादादिकम् अन्ये केचन आचार्याः निरूपयन्ति। प्रकृते वयं तान् पक्षान् पश्यन्तः गच्छामः। प्रथमं तावत् बिम्ब प्रतिबिम्बवादः निरूपितः अस्ति। तद् निरूपयामि। अत्र ग्रन्थपङ्क्तिं पश्चात् योजयामि। अपेक्षितम् अंशं प्रागेव कथयामि, ततः अनन्तरं ग्रन्थपङ्क्तिसमन्वयं करोमि। बिम्ब प्रतिबिम्बवादः इति एकः प्रसिद्धः वादः। सूर्यः बिम्बस्थाने वर्तते। सूर्यस्य प्रतिबिम्बः जले पतति। जले पतति यः प्रतिबिम्बः सः प्रतिबिम्बसूर्यः इति कथ्यते। अन्यः यः प्रकाशमानः सूर्यः सः बिम्बसूर्यः इति कथ्यते। सूर्यस्य प्रतिबिम्बं यत् जलं गृह्णाति तत् उपाधिः इति पदेन प्रकृते कथ्यते। तथा च सूर्यः एकः चेदपि उपाधिवशात् अनेकः भवितुम् अर्हति इति स्थितिः। एवमेव प्रकृते अपि आत्मा एकः चेदपि उपाधिवशात् अनेकः भवति। प्रथमं तावत् संक्षेपशारीरक आचार्याणां मतं निरूप्यते। संक्षेपशारीरकम् इति ग्रन्थः
सर्वज्ञात्ममुनयः तत् प्रणीतवन्तः सन्ति। तेषाम् अयमाशयः बिम्बस्थाने वर्तते, सूर्यस्थाने वर्तते शुद्धं चैतन्यं, तस्य सूर्यस्थाने विद्यमानस्य बिम्बचैतन्यस्य अज्ञाने प्रतिबिम्बः ईश्वरः इति कथ्यते। एवमेव तस्यैव बिम्बचैतन्यस्य अंतःकरणे प्रतिबिम्बः जीवचैतन्यम् इति कथ्यते। कार्योपाधिरयं जीवः कारणोपाधिरीश्वरः इति श्रुतिः। कार्यं जीवस्य उपाधिः, कारणम् ईश्वरस्य उपाधिः इति सामान्यः श्रुतेः अर्थः। तथा च एतस्मिन् पक्षे बिम्बस्थाने शुद्धं चैतन्यं वर्तते, प्रतिबिम्बस्थाने जीवचैतन्यम् अनन्तरम् ईश्वरचैतन्यं वर्तते। एतादृशमेव पक्षं निरूपयन्ति वार्तिककाराः, परन्तु अत्र कश्चित् विशेषो वर्तते। कः विशेषः इत्युक्ते संक्षेपशारीरकाचार्याणां मते प्रतिबिम्बं स्वरूपतः सत्यम् एव, प्रतिबिम्बं प्रतिबिम्बत्वेन रूपेण असत्यं, स्वरूपेण तु सत्यम् इति संक्षेपशारीरकाचार्याः वदन्ति। परन्तु वार्तिककाराः ये वर्तन्ते, आभासवादम् उपस्थापयन्ति वार्तिककाराः, ते प्रतिबिम्बस्य स्वरूपतः मिथ्यात्वं वदन्ति। बिम्बम् अन्यदेव, प्रतिबिम्बम् अन्यदेव, प्रतिबिम्बं स्वरूपतः मिथ्या इति वदन्ति। तं पक्षं वयं त्यक्तवन्तः स्मः, परन्तु पश्चात् यदा पठामः तदा तु सः पक्षः स्पष्टः भवति। यत्र प्रतिबिम्बं बिम्बात् भिन्नम् इति कथ्यते तत्र आभासवादः इति व्यवहारः। यत्र तु बिम्बं प्रतिबिम्बात् अन्यत् न, वस्तु स्वरूपतः प्रतिबिम्बं मिथ्या न इति अभ्युपगम्यते, तत्र तु बिम्ब प्रतिबिम्बवादः इति व्यवहारः क्रियते। तथा च यथा संक्षेपशारीरकाचार्याणां मतमस्ति तद्वदेव आभासवादिनां वार्तिककाराणाम् अपि मतमस्ति। ईषद्वैलक्षण्यं यदस्ति तत्तु सूचितम् एव, परन्तु इदं नाभ्युपगच्छन्ति विवरणाचार्याः। यदि तावत् प्रतिबिम्बस्थाने ईश्वरः भवति तर्हि प्रतिबिम्बग्राहक उपाधिनिष्ठाः दोषाः प्रतिबिम्बिते अपि आयान्ति। यदा जले तरंगाः आगच्छन्ति तदानीं तत् प्रतिबिम्बित सूर्यः अपि चलति खलु। एवमेव अविद्यानिष्ठाः दोषाः ईश्वरे अपि स्युः, परन्तु ईश्वरः शुद्धः इति शास्त्रे प्रसिद्धम्। अतः किं कुर्वन्ति इत्युक्ते बिम्ब प्रतिबिम्बवादम् एव उपस्थापयन्ति, ईषत् प्रकारान्तरेण उपस्थापयन्ति। बिम्बस्थाने वर्तते ईश्वर चैतन्यं, प्रतिबिम्बस्थाने वर्तते जीव चैतन्यम् इति एते आचार्याः वदन्ति। प्रतिबिम्बस्य ग्राहकः उपाधिः कः इत्युक्ते अज्ञानम् उपाधिः। अज्ञानम् उपाधिः ईश्वरस्य ग्रहणं क्षम्यताम्, ईश्वर प्रतिबिम्बस्य ग्रहणं करोति, सः एव जीवः। परन्तु अंतःकरणं जीवस्य विशेष अभिव्यक्ति स्थानं भवति। अज्ञानम् एव उपाधि, तत्र क्लेशो नास्ति, परन्तु अंतःकरणे एव जीवस्य विशेषतः अभिव्यक्तिः भवति। अतः अंतःकरणावच्छिन्न अज्ञाने जीवस्य प्रतिबिम्बः भवति इति शास्त्रे व्यवहारः क्रियते। अत्र लक्षणे ईषत् परिष्कारः अपेक्षितः अस्ति। यदि अंतःकरणावच्छेदेन अज्ञाने प्रतिबिम्बितं चैतन्यं जीवः इति कथ्यते, तर्हि सुषुप्त्यवस्थायाम् अंतःकरणं नास्ति इति कृत्वा तदानीं जीवः नास्ति वा नास्ति इति प्रश्नः कदाचित् स्यात्। अतः किं कुर्वन्ति इत्युक्ते अंतःकरण तत्
संस्कारावच्छिन्न अज्ञान प्रतिबिंबितं चैतन्यं जीवः इति लक्षण परिष्कारं कुर्वन्ति। अंतःकरण तत्संस्कारयोः मध्ये अन्यतरावच्छिन्न अज्ञान प्रतिबिंबः यः सः जीवः इति अर्थः विवक्षितः अस्ति। अत्र अन्यतरावच्छिन्न इति पदं मया प्रयुक्तं टीकादिकम् अवलोक्य। ग्रन्थे तु अन्यतर शब्दस्य प्रयोगः नास्ति, परन्तु अन्यतर शब्दस्य प्रयोगः यदा क्रियते तदानीमेव लक्षणं सम्यक् भवति। यदा मनः स्वरूपेण अस्ति तदा संस्कारात्मना नास्ति, यदा संस्कारात्मना एव अस्ति तदा स्वरूपेण मनः नास्ति। अतः किम् इत्युक्ते अत्र अन्यतर शब्द प्रयोगं कृत्वा एव लक्षणं वक्तव्यं। तथा च अंतःकरणं नाम स्थूलावयवं मनः, सूक्ष्म तत्संस्कारः नाम सूक्ष्मावस्थं मनः। तत्र तयोः अन्यतर विशिष्टं यत् अज्ञानं वर्तते तद अज्ञानम् एव जीवस्य उपाधिः। तथा च एतेषां मते ईश्वर चैतन्यं बिंबस्थानीयं, जीव चैतन्यं प्रतिबिंबस्थानीयं। शुद्धं चैतन्यं तर्हि कस्मिन् स्थाने वर्तते? शुद्धं चैतन्यं तावत् उभय अनुस्यूतं चैतन्यं वर्तते। इतः परं पंक्तयः योज्यन्ते, पंक्तिपठनं करोमि। अज्ञान उपहितं बिंब चैतन्यम् ईश्वरः। प्रथमं विवरणाचार्याणाम् एव पक्षम् उपस्थापयन्ति। अज्ञान उपहितं बिंब चैतन्यम् ईश्वरः, बिंबस्थाने विद्यमानं चैतन्यम् ईश्वरः। अंतःकरण तत्संस्कारावच्छिन्न अज्ञान प्रतिबिंबितं चैतन्यं जीवः। अंतःकरण तत्संस्कार अन्यतरावच्छिन्न अज्ञान प्रतिबिंबितम् इति विवक्षा। अंतःकरण तत्संस्कारावच्छिन्न अज्ञान प्रतिबिंबितं चैतन्यं जीवः इति विवरणकाराः स्पष्टम्। अज्ञान प्रतिबिंबितं चैतन्यम् ईश्वरः। इदानीं संक्षेप शारीरककाराणां मतम्। अज्ञान प्रतिबिंबितं चैतन्यम् ईश्वरः, बुद्धि प्रतिबिंबितं चैतन्यं जीवः, बुद्धौ प्रतिबिंबितं चैतन्यं जीवः। अज्ञान उपहितं बिंब चैतन्यं शुद्धम् इति संक्षेप शारीरककाराः। शुद्धं चैतन्यम् अज्ञान उपहितं यद्वर्तते तत् बिंबस्थाने वर्तते इति एते कथयन्ति। इदानीम् अस्तु, अज्ञाने प्रतिबिंबः इति स्वीक्रियतां, बुद्धौ वा प्रतिबिंबः इति स्वीक्रियताम्, अथवा अंतःकरणे वा प्रतिबिंबः इति स्वीक्रियताम्। एतावता अपि लोके व्यवहारः यः वर्तते, जीवाः अनेके सन्ति इति, सः व्यवहारः कथम् उपपादितः भवति इति तत्र उच्यते। उपाधि नानात्वात् तदुपहित जीव चैतन्ये अपि नानात्व व्यवहारः भवति। अनेक इदानीं जलस्य प्रतिबिंबम् क्षम्यतां, सूर्यस्य प्रतिबिंबम् अनेकानि जलानि गृह्णन्ति। तदानीं जलम् अनेकम् अस्ति इति कृत्वा प्रतिबिंबाः अपि अनेके भवन्ति। एवमेव प्रकृते अपि अंतःकरणानि अनेकानि सन्ति। अतः अंतःकरणे प्रतिबिंबितं चैतन्यम् अपि एकं न अनेकं, तथा च अनेके जीवाः इति व्यवहारः उपपादितो भवति। पंक्तिं पठामि। अनयोः पक्षयोः, विवरणाचार्याणां पक्षः अनन्तरं संक्षेप शारीरककाराणां पक्षः। अनयोः पक्षयोः बुद्धिभेदात् जीवनानात्वं। पूर्वमेव मया उक्तं, प्रतिबिंबस्य प्रतिबिंबत्वेन रूपेण मिथ्यात्वम् अस्ति चेदपि स्वरूपेण मिथ्यात्वं नास्ति इति। तथा च प्रतिबिंबः यः जीवः वर्तते सः स्वरूपेण सत्यः एव। तथा च किम् आगतम् इत्युक्ते, तत्त्वमसि इति वाक्ये जहदजहल्लक्षणा एव स्वीक्रियते इति आगच्छति। एतत् पक्षस्य निरूपणात् प्राक् वस्तुतः
आभासवादस्य अवगमः अपेक्षितः। अतः एतावदेव सद्यः अवगच्छामः। यतः आभासवादं यदा पठामः तदानीम् अत्र विद्यमानः कश्चन विशिष्टः अंशः अवगम्यते। सद्यः तु एतावद् अवगच्छामः। प्रतिबिम्बः पारमार्थिकः वर्तते, जीवः पारमार्थिकः अस्ति। जीवः प्रतिबिंबत्वेन रूपेण मिथ्या चेदपि स्वरूपेण मिथ्या नास्ति। अतः तत्त्वमसि इति वाक्ये तत् त्वं पदे जहदजहल्लक्षणा एव स्वीक्रियते इति। पंक्तिं पठामि। प्रतिबिंबस्य पारमार्थिकत्वात् जहदजहल्लक्षणा एव तत्त्वमादिपदेषु इममेव च प्रतिबिंबवादम् आचक्षते। अयमेव वादः प्रतिबिंबवादः इति उच्यते, अथवा बिंब प्रतिबिंबवादः इति कथ्यते। आभासवादस्य विषये मया कथनं तु कृतमस्ति, परन्तु तत् प्रागेव अस्ति, तत् पुनः पर्यालोचयामः। बिंब प्रतिबिंबवादं भामतीकाराः वाचस्पतिमिश्राः नैव अभ्युपगच्छन्ति। तेषाम् अयम् आशयः वर्तते, रूपवान् यः पदार्थः सः एव पदार्थः रूपवति पदार्थे प्रतिबिंबितः भवति इति लोके दृष्टम्। सूर्यः इति रूपवान् पदार्थः, जलम् इति रूपवान् पदार्थः। जले रूपवति पदार्थे सूर्यस्य रूपवतः प्रतिबिंबः भवितुम् अर्हति, परन्तु आत्मनः प्रतिबिंबः भवितुं नार्हति। किमर्थम्? आत्मा निरूपः अस्ति। अज्ञाने च प्रतिबिंबः भवितुं नार्हति, अज्ञानम् अपि निरूपम् अस्ति इत्यतः। अतः बिंब प्रतिबिंबवादं परित्यज्य अवच्छेदवादम् उपस्थापयन्ति। एतेषाम् आशयः एवं वर्तते, अहम् अद्वितीयम् आत्मानं नैव जानामि, अहम् ईश्वर चैतन्यं वा न जानामि इत्यादि अनुभवः वर्तते। अतः यत् अनवच्छिन्नं चैतन्यं वर्तते तद् चैतन्यम् अज्ञानस्य विषयः भवति। अज्ञानस्य विषयः कः इत्युक्ते अनवच्छिन्नं चैतन्यं तदेव ईश्वर चैतन्यम् इति च उच्यते। तथा च अनवच्छिन्नं चैतन्यम् अज्ञानस्य विषयीकृतम् अज्ञानेन विषयीकृतं चैतन्यम् ईश्वरः इति कथ्यते। अज्ञानस्य आश्रयः कः इत्युक्ते अज्ञानस्य आश्रयः भवति जीवः। पूर्वस्मिन् पक्षे विवरणाचार्याणां पक्षे अज्ञानस्य आश्रयः अपि क्षम्यताम्, अज्ञानस्य आश्रयः अज्ञानस्य विषयः ईश्वरः। अस्मिन् पक्षे तु अज्ञानस्य आश्रयः जीवः, अज्ञानस्य विषयः ईश्वरः इति भेदः। किमर्थम् इति अन्यत्र विस्तरः द्रष्टव्यः अस्ति। तथा च अज्ञानस्य विषयीभूतं चैतन्यं यद्वर्तते तत् ईश्वर चैतन्यम्, अज्ञान आश्रयीभूतं चैतन्यं यद्वर्तते तत् जीव चैतन्यम् इति उच्यते। एतैः अवच्छेदवादः स्वीकृतः अस्ति। अनवच्छिन्नं चैतन्यम् ईश्वर चैतन्यम्, अज्ञानेन अवच्छिन्नं चैतन्यं जीव चैतन्यम् इति एतैः स्वीक्रियते। पंक्तिं पठामि। अज्ञान विषयीकृतं चैतन्यम् ईश्वरः, अज्ञान आश्रयीभूतं च जीवः इति वाचस्पतिमिश्राः। इदम् एकं स्मर्तव्यमस्ति। विवरणाचार्याणां पक्षे अज्ञानस्य आश्रयः अज्ञानस्य विषयः च ईश्वर चैतन्यम्। एतेषां मते तु अज्ञानस्य विषयः एव ईश्वर चैतन्यम्, अज्ञानस्य आश्रयः जीव चैतन्यम्। एतेषां पक्षे अपरः अपि विशेषः अस्ति। पूर्वं तावत् एकम् एव अज्ञानम् इति स्वीकृतम् आसीत्। अस्मिन् पक्षे तावत् अज्ञान नानात्वम् अभ्युपगम्यते। किमर्थम् अज्ञान नानात्वम् इत्युक्ते
एकस्य मोक्षः जातः चेत् तदानीम् अज्ञानम् एकमेव खलु, तद् अज्ञानं नष्टमेव। तथा च सर्वेषाम् अपि मुक्तिः स्यात् इति आपत्तिः भवति। अतः एते किं कुर्वन्ति इत्युक्ते प्रतिजीवम् अज्ञानं भिद्यते इति वदन्ति। चैत्रः अस्ति, मैत्रः अस्ति, चैत्रस्य अज्ञानम् अन्यदेव, मैत्रस्य अज्ञानम् अन्यदेव। चैत्र अज्ञानम् अन्यत्, मैत्र अज्ञानम् अन्यत् इति स्वीकृतं खलु। अनेन एव जीवनानात्वम् अपि उपपादितं भवति। अज्ञानानि अनेकानि सन्ति, अतः जीवाः अपि अनेके। पूर्वं तावत् बुद्धिभेदात् जीवनानात्वं निरूपितम् आसीत्, अस्मिन् पक्षे अज्ञाननानात्वात् जीवनानात्वं निरूप्यते। पंक्तिं पुनः अग्रिमां पंक्तिं पठामि। अस्मिंश्च पक्षे अज्ञाननानात्वात् जीवनानात्वम्। इतः परम् एकः अन्यः अपि विशेषः अस्ति अस्मिन् पक्षे, तदुच्यते अज्ञानं कारणं जगत् प्रति। इदं तु वेदान्तशास्त्रे प्रसिद्धमेव। चैत्रस्य अज्ञानम् अन्यत्, मैत्रस्य अज्ञानम् अन्यत् इति मया एतावता निरूपितम्। तदनुसारेण चैत्रस्य अज्ञानम् अन्यत्, मैत्रस्य अज्ञानम् अन्यत् इति कृत्वा चैत्र अज्ञानकृतः यः प्रपञ्चः सः अपि अन्यः, मैत्र अज्ञानकृतः प्रपञ्चः अपि अन्यः। मया यः प्रपञ्चः दृश्यते सः अन्यः, भवद्भिः यः प्रपञ्चः दृश्यते सः प्रपञ्चः अपि अन्यः। किमर्थम् इत्युक्ते मदीय अज्ञानेन मम प्रपञ्चः सृष्टः खलु। तथा च मम प्रपञ्चः अन्यः, भवताम् अन्येषां प्रपञ्चः अन्यः। चैत्रस्य प्रपञ्चः अन्यः, मैत्रस्य प्रपञ्चः अन्यः एव। एवं निरूपणेन एव अन्यः अपि अर्थः सिद्धः भवति। कः अर्थः इत्युक्ते जीवः अज्ञानस्य आश्रयः, अज्ञानस्य आश्रयः, क्षम्यता, अज्ञानस्य आश्रयः, हाँ, बुद्धिः इति पदेन अन्तःकरणमेव निर्दिष्टं वा इति प्रश्नः कृतः अस्ति। बुद्धिः इति पदेन अन्तःकरणम् एव विवक्षितमस्ति, तत्र क्लेशो नास्ति। पुनः निरूपयामि। अज्ञानं यद्वर्तते तत् जीवाश्रितं, जीवाश्रित अज्ञानस्य परिणामः अयं प्रपञ्चः इति उक्तम्। एतेन जीवः एव जगत् प्रति उपादानं कारणम् इति च सिद्धं भवति। अस्मिन् पक्षे ईश्वरः जगतः उपादानं कारणं न, किन्तु जीवः एव उपादानं कारणम्। उदाहरणं किमपि लोके दृष्टमस्ति वा इत्युक्ते अवश्यं दृष्टमस्ति। स्वप्नकाले अहं स्वस्मिन्नेव सर्वं प्रपञ्चं पश्यामि। एवमेव अहम् अज्ञानेन उपहितः सर्वं प्रपञ्चं कल्पयामि इति व्यवस्था एतैः उपपाद्यते। पंक्तिं पठामि। प्रतिजीवं च प्रपञ्च भेदः जीवस्य स्व अज्ञान उपहिततया जगदुपादानत्वात्। जगतः उपादानं कारणं जीवः एव, ईश्वरः न। प्रत्यभिज्ञा चापि सादृश्यात्। भोः, मया मदीय अज्ञानेन अन्यः प्रपञ्चः उत्पादितः, चैत्रेण तदीय अज्ञानेन अन्यः प्रपञ्चः उत्पादितः चेत् चैत्रः यं घटं पश्यति तमेव घटम् अहं पश्यामि इति अनुभवः कथं भवति इति चेत् अतिसादृश्यात् तथा अनुभवः भवति। इदानीं यः तावत् ईश्वरः एव जगतः कर्ता इति अभ्युपगच्छति, तस्य पक्षे अहं विद्यमानां प्रक्रियां प्रदर्शयामि। पुरतः शुक्तिका वर्तते, शुक्तिकायाम् उभाभ्यां रजतं दृश्यते। चैत्रेण अपि रजतं दृश्यते, मैत्रेण अपि रजतं दृश्यते। इदानीं चैत्रेण यद् रजतं दृष्टं तत्प्रति कारणं किम् इत्युक्ते चैत्र अज्ञानम् एव कारणम्।
मैत्रेण यद् रजतं दृष्टं तद् रजतं प्रति कारणं किम् इत्युक्ते मैत्ररजतम् एव। परन्तु उभाभ्यामपि सम्भाषणं यदा क्रियते तदा भो भवता यद् रजतं दृश्यमानम् अस्ति तदेव रजतं मयापि दृश्यमानम् अस्ति इति उच्यते। कथम अत्र व्यवस्था इति तेषां समीपे यदा पृच्छामः तदा ते वदन्ति अतिसादृश्यात् इति। एवमेव प्रकृते अपि अतिसादृश्यात् यः घटः त्वया दृश्यते सः एव घटः मयापि दृश्यते इति अनुभवो भवति। वस्तुतस्तु तेन घटः यः तदीय अज्ञानेन उत्पादितः घटः अन्यः एव, मदीयाज्ञानेन उत्पादितः घटः अन्यः एव। तदेव उच्यते प्रत्यभिज्ञा चापि सादृश्यात्। भोः यद्यपि इदं सम्यक् तथापि श्रुतयः तावत् ईश्वरः जगतः कारणम् इति उपपादयन्ति। यदि जीवः कारणं स्यात् तर्हि ताः श्रुतयः कुप्येरन् खलु इति। तत्र उच्यते माया अथवा अज्ञानं प्रपंच आकारेण परिणमते। यथा मृत्तिका घटाकारेण परिणमते तद्वत् प्रपंचाकारेण अज्ञानं परिणमते। इदं यत् अज्ञानं वर्तते तस्य अज्ञानस्य विषयः भवति ईश्वरः। तथा च प्रपंचाकारेण परिणममानायाः मायायाः विषयो भवति ईश्वरः। इदमेव शास्त्रे अधिष्ठानम् इति पदेनापि कथ्यते। आरोप्याकारेण परिणममान मायाधिष्ठानत्वं माया विषयत्वम् अधिष्ठानत्वम्। अथवा एवमपि कथयितुं शक्यते क्षुप्तिरजतस्थलं स्वीकृत्य रजताकारेण परिणममान माया विषयत्वम् अधिष्ठानत्वम् इति। एवमेव प्रकृते अधिष्ठानम् ईश्वर चैतन्यं कथम् इत्युक्ते प्रपंचाकारेण माया परिणमते तस्याः मायायाः विषयः ईश्वर चैतन्यं। तथा च प्रपंचाकारेण परिणममान मायायाः विषयः ईश्वर चैतन्यम् इति कृत्वा ईश्वर चैतन्ये कारणत्व व्यपदेशः क्रियते गौण्यावृत्त्या। वस्तुतस्तु ईश्वरः कारणं न। पंक्तिः अग्रे पठ्यते ईश्वरस्य च सप्रपंच जीवा विद्याधिष्ठानत्वेन कारणत्वोपचारात् इति। अत्र वाक्ये अधिष्ठानत्वेन इति कथनं कृतमस्ति। मया यद् लक्षणम् उक्तं तदत्र न योजनीयमस्ति। अत्र अधिष्ठानत्वेन इत्यस्य केवलं विषयत्वेन इत्येव अर्थः। ततः प्राक् यद्यदपेक्षितं तद् ग्रन्थकाराः स्वयं पूरितवन्तः सन्ति। अतः पश्यन्तु सप्रपंच जीवा विद्याधिष्ठानत्वेन जीवनिष्ठा या अविद्या तदधिष्ठानत्वेन तद्विषयत्वेन कारणत्वोपचारः ईश्वरे भवति इति अर्थः। अयमेव अवच्छेदवादः। अयं यः वादः अस्ति अयम् अवच्छेदवादः। अत्र ग्रन्थे निरूपणं नास्ति इदानीं यः अंशः उच्यते, परन्तु सः अंशः अवधेयः अस्ति इति कृत्वा मया उच्यते। सिद्धान्तलेशसंग्रहे तावत् वार्तिककाराणां भामतीकाराणाम् अवच्छेदवादः एवं न निरूपितः अस्ति, ईषद् विलक्षणरूपेण निरूपितः अस्ति। ईश्वरः एव जगदुपादानं कारणम्। ईश्वरः जगदाकारेण विवर्तते इति निरूपणं तत्र कृतमस्ति। ईश्वरः जगदाकारेण विवर्तते इति निरूपणं। माया तावत् जगत् प्रति उपादानं कारणमेव न इति च तत्र निरूपणं कृतमस्ति। माया तावत् केवलं सहकारी कारणं न तु उपादानं कारणम्। उपादानं कारणं किम् इत्युक्ते चैतन्यम् ईश्वर चैतन्यम् एव उपादान कारणम् इति तत्र निरूपितम् अस्ति।
तत् मनसि स्थापयित्वा अस्माकं कदाचित् प्रश्नः भवति, तत्र अन्यत् निरूपितं खलु, अत्र अन्यत् कथं निरूप्यमाणम् अस्ति। उभयम् अपि भामतीकाराणां वचनम् इत्येव ग्रन्थकारैः उच्यमानमस्ति। नाम अत्र स्वामिनः मधुसूदन सरस्वती स्वामिनः ईश्वरस्य कारणत्वं निराकुर्वन्तः सन्ति, तत्र दीक्षितेन्द्राः ईश्वरस्य कारणत्वम् उपस्थापयन्तः सन्ति। अत्र मायायाः उपादानत्वं स्वीकुर्वन्तः सन्ति, दीक्षितेन्द्राः तावत् मायायाः उपादानत्वं निराकृतवन्तः सन्ति। तर्हि अवश्यं प्रश्नः जायते। तत्र इदं समाधानमस्ति। अवच्छेदवादः यः तत्र उपपादितः अस्ति सः एव भामतीकाराणां प्रधानः पक्षः। ईश्वरः अन्या सर्वापि व्यवस्था तथैव रक्षणीया अस्ति, तत्र क्लेशो नास्ति। अज्ञान नानात्वम् अपि स्वीक्रियतां, क्लेशो नास्ति। परन्तु ईश्वरः जगदुपादानं न इति यदुक्तं तन्न ईश्वरः एव जगदाकारेण परिणमते, सः एव मुख्यः पक्षः। एवमेव अज्ञानं जगदुपादानं न सह कार्यकारणम् इति यदुक्तं सः एव मुख्यः पक्षः। अयं तु पक्षः तावत् प्रकारान्तरेण उपपादितः अस्ति कल्पतरु इत्यादिषु। किं जातमस्ति इत्युक्ते मायां तु प्रकृतिं विद्यात् मायिनं तु महेश्वरम् इत्यादि श्रुतयः वर्तन्ते। जीवस्य कारणत्वबोधिकाः अपि काश्चन श्रुतयः वर्तन्ते। ताः श्रुतयः स्वीकृत्य इयमपि काचित् प्रक्रिया भवितुमर्हति इति ग्रन्थकाराः प्रदर्शितवन्तः सन्ति। अतः विरोधः अत्र न चिन्तनीयः। पंक्तिं पुनः पठामि। ईश्वरस्य च सप्रपंच जीवा विद्याधिष्ठानत्वेन कारणत्वोपचारात् इति अयमेव च अवच्छेदवादः इति कथ्यते। इतः परम् एकजीववादः निरूप्यते। एकजीववादे एकः एव जीवः इत्युक्ते अवश्यम् एकः एव, अनेके जीवाः सन्ति इति प्रतिभाति खलु इत्युक्ते सः भ्रमः। कथं भ्रमः जायते, किं तत्र कारणम् इत्युक्ते देहभेदः एव तत्र कारणम्। अत्र बिम्ब प्रतिबिम्बवादवत् कापि व्यवस्था अस्ति वा इत्युक्ते अवश्यं व्यवस्था अस्ति। अज्ञान उपहितं बिम्बचैतन्यम् ईश्वरः, अज्ञाने प्रतिबिम्बितं जीवचैतन्यम् इति उच्यते। अनन्तरं प्रकारान्तरेण अपि निरूपणं क्रियते। अज्ञान अनुपहितं चैतन्यं शुद्धं चैतन्यं तदेव ईश्वर चैतन्यम्, अज्ञान उपहितं चैतन्यं जीव चैतन्यम् इति। एतस्मिन् पक्षे एकः एव जीवः इति स्वीकरणात् व्यवहारः कथम् उपपाद्यते इत्युक्ते अयं यः एकजीववादः वर्तते सः उत्तमाधिकारिणां कृते वर्तते। अतः उत्तमानां कृते निरूपितः अस्ति इति कृत्वा व्यवहारः अपि तदनुसारेण एव उपपादनीयः भवति। व्यवहारः कथम् उपपाद्यते इति पश्चात् आचार्याः स्वयं कथयन्ति। आदौ पङ्क्तिं पठामि, एतावत्पर्यन्तं यावत् अधीतं तावत् योजयामः। अज्ञान उपहितं बिंब चैतन्यम ईश्वरः, अज्ञान प्रतिबिंबितं चैतन्यम अज्ञान प्रतिबिंब चैतन्यम जीवः इति वा अयम् एकः पक्षः। अज्ञान अनुपहितं शुद्ध चैतन्यम ईश्वरः, अज्ञान उपहितं जीवः इति वा मुख्यः वेदांत सिद्धान्तः एकजीववादाख्यः एकजीववादाख्यः कश्चन मुख्यः सिद्धान्तः। अस्मिन् पक्षे यदा अस्माभिः किञ्चित् दृश्यते तदानीमेव सृष्टिः भवति इति अभ्युपगम्यते। किमर्थं तथा अभ्युपगम्यते इति निरूपणीयमस्ति। निरूपयामि, एकं क्षणम्। ये पदार्थाः मिथ्याभूताः सन्ति ते पदार्थाः यदा
प्रतीयन्ते तदा एव भवन्ति, यदा न प्रतीयन्ते तदा न भवन्ति इति अस्माभिः लोके अनुभूतमस्ति। शुक्तिकायाम् अनिर्वचनीयं रजतम् उत्पद्यते। इदं रजतं यदा दृश्यते तदा एव अस्ति, यदा न दृश्यते तदा नास्ति इति स्थितिः। इदमेव ज्ञातैकसत्ताकम् इत्यादि पदेनापि अन्यत्र पठितं भवति। यदा ज्ञायते तदानीमेव सत्ता, यदा न ज्ञायते तदानीं सत्ता नास्ति इति। इदानीं ये व्यावहारिकाः पदार्थाः सन्ति तेऽपि पदार्थाः मिथ्याभूताः एव खलु। तेऽपि पदार्थाः मिथ्याभूताः इति कृत्वा यदा प्रतीयन्ते तदा एव सन्ति, यदा न प्रतीयन्ते तदा न सन्ति इति उच्यते। इदानीम् अहं घटं पश्यामि तदानीमेव घटः अस्ति, यदा घटं न पश्यामि तदानीं घटः नास्ति। एतादृशः वादः दृष्टिसृष्टिवादः इति कथ्यते। दृष्टिसमसमया सृष्टिः इति वादः। दृष्टिः नाम ज्ञानं, ज्ञानं यदा तदा एव सृष्टिः। पूर्वं किमासीत्? ईश्वरः जगत् सृजति तद्वयं पश्यामः। सृष्टदृष्टिवादः आसीत्। सृष्टः प्रपञ्चः अस्माभिः दृश्यते इति वादः आसीत्। इदानीं तु दृष्टिः यदा तदानीमेव सृष्टिः, ज्ञानं यदा तदानीमेव सृष्टिः भवति। किमर्थम् इत्युक्ते शुक्तिरजतस्थले एवमेव दृष्टमस्ति, अतः एव अनेन जीवः एव जगत्प्रति कारणम् इत्यपि अर्थः सिद्ध्यति। पूर्वं तु ईश्वरः सृष्टवान् आसीत्, तद् वयं पश्यामः इति आसीत्। इदानीम् अहं यदा पश्यामि इति उक्तं खलु। अतः जीवः एव उपादानं कारणं भवति, जीवः एव निमित्तं कारणं भवति। यथा स्वप्ने किञ्चित् गजादिकं दृश्यते, तत्प्रति निमित्तकारणम् अपि जीवः, उपादानकारणम् अपि जीवः। एवमेव व्यावहारिकः प्रपञ्चः इति यत् प्रसिद्धं वर्तते, तादृशप्रपञ्चं प्रत्यपि जीवः एव उपादानं, जीवः एव निमित्तं। पङ्क्तयः योज्यन्ते। इममेव दृष्टिसृष्टिवादम् आचक्षते। अस्मिंश्च पक्षे जीवः एव स्व अज्ञानवशात् जगदुपादानं निमित्तं च भवति। दृश्यं सर्वं प्रातीतिकं यदा प्रतीयते तदानीमेव अस्ति, वस्तुतः यदा न प्रतीयते तदा नास्ति। इतः परं जीवनानात्वं तु प्रतीयते खलु, तत् कथम् इति चेत् तस्य समाधानं देहभेदाच्च जीवभेदभ्रान्तिः। जीवाः अनेके इति तावत् भ्रान्तिरेव। एवं जीवभेदभ्रान्तिः भवतु, परन्तु शास्त्रीया व्यवस्था कथम् उपपाद्यते? का शास्त्रीया व्यवस्था इत्युक्ते आचार्यः कश्चन माम् उपदिशति इत्यादिकं तु वक्तव्यं। शास्त्रम् अन्यद् वर्तते, तत् शास्त्रम् अहं पठामि गुरुमुखात्, ततः अनन्तरं श्रवणादिकम् अनुतिष्ठामि, ततः अनन्तरम् आत्मसाक्षात्कारः मम जायते इति वक्तव्यम्। इदं कथम् उपपाद्यते इति प्रश्नः। अस्य प्रश्नस्य समाधानम् एवमस्ति। विद्यार्थं पूर्वं कर्मानुष्ठानं क्रियते। तमेतं वेदानुवचनेन ब्राह्मणाः विविदिशन्ति इत्यादि श्रुतिः अत्र स्मर्तव्या। अनया स्मृत्या विद्यार्थं कर्मानुष्ठानम् उच्यमानम् अस्ति। विनियुज्यते वस्तुतः न विधीयते, अन्यत्र यानि विहितानि सन्ति कर्माणि तानि विद्यार्थत्वेन विनियुज्यन्ते। विद्यायाः उत्पत्त्यर्थं विद्यायाः साधनत्वेन तेषां विनियोगः क्रियते इति स्थितिः। इदानीं तेन कर्मानुष्ठानं कृतमस्ति, कर्मानुष्ठानेन अपूर्वं जातमस्ति। इदम् अपूर्वम् इति खलु। एतद् अपूर्ववशादेव सः
स्व अज्ञानम् आश्रित्य गुरुं कल्पयति, गुरुः मां प्रति उपदिशति इति च कल्पयति, ततः अनन्तरं गुरुः माम् उपदिशति, उपदेशादनन्तरम् अहं श्रवणादिकम् अनुतिष्ठामि, श्रवणादिकम् अनुष्ठाय मोक्षं प्राप्नोमि इति व्यवस्था उपपाद्यते। एवम् अस्ति चेदपि शास्त्रे शुकादीनां मोक्षः जातः इति तु अस्ति खलु, तत् कथम् उपपाद्यते? तत्र उच्यते शुकादीनां मोक्षः प्राप्तः इति तावत् अर्थवादः एव वस्तुतः नास्ति। पङ्क्तयः एकस्य एव च स्वकल्पित गुरुशास्त्रादि उपबृंहित श्रवण मननादि दार्ढ्यात् आत्मसाक्षात्कारे सति मोक्षः एकः एव जीवः, तस्य अज्ञानं निवृत्तं चेत् मोक्षः एव। शुकादीनां च मोक्षश्रवणं तु अर्थवादः। शुकादीनां यद् मोक्षश्रवणं वर्तते तत्तु अर्थवादः इत्येव स्वीकर्तव्यं, तत्र तात्पर्यं नास्ति इति अभिप्रायः। यथा प्रजापतिः होमं कृतवान् अथवा यागं कृतवान् इत्यादि अर्थवादवाक्यानि वर्तन्ते वेदे, तेषाम् अर्थवादवाक्यानां स्वार्थे प्रामाण्यं नास्ति। एवमेव शुकादीनां मोक्षप्रतिपादकं यद्वाक्यं वर्तते तदपि वाक्यं स्वार्थे तात्पर्यवत् न इति स्वीकर्तव्यम् इति अभिप्रायः। एवं व्यवस्था उपपादिता चेदपि अन्या व्यवस्था उपपादयितुं न शक्यते इति आक्षेपः पुनः क्रियते। छान्दोग्ये सदेव सौम्येदम् अग्र आसीत् एकमेवाद्वितीयम् इति उपक्रमः अस्ति। तत्र सदाख्या देवता काचित् निर्दिष्टा, तस्याः सकाशात् एव तेजसः उत्पत्तिः आम्नाता वर्तते, तत्तेज असृजता इति। ततः अनन्तरं श्वेतकेतुं प्रति पिता उपदिशति तत्त्वमसि इति। अत्र तत्पदेन किं परामृश्यते इत्युक्ते पूर्वं यत् जगत्कारणम् उक्तमस्ति तदेव परामृश्यते। अस्माभिः एतावता निरूपित प्रकारेण जीवः जगत्कारणम्, तर्हि जीवस्य एव परामर्शः स्यात्, न तु ईश्वरस्य। परन्तु तत्त्वमसि इति वाक्येन तावत् ईश्वरस्य परामर्शः इष्यते इति। तथा च अत्र क्लेशः अवशिष्यते खलु इति प्रश्ने सति तत्र उच्यते सत्यादिपदं यथा कारणादिकम् अनुपस्थाप्य लक्षणया शुद्धम् एव उपस्थापयति। इदम् अस्माभिः पुष्कराचार्याणां पाठे पठितमस्ति। सत्यादिपदं कारणादिकम् अनुपस्थाप्य, कारणत्वादिकम् अनुपस्थाप्य एव शुद्धं चैतन्यम् उपस्थापयति खलु। एवमेव इदं तत्पदम् अपि लक्षणया जगत्कारणम् जगत्कारणत्व विशिष्टं चैतन्यम् अनुपस्थाप्य लक्षणया शुद्धं चैतन्यं वा अथवा ईश्वर चैतन्यम् उपस्थापयति। शुद्धं चैतन्यम् इति मास्तु, ईश्वर चैतन्यम् उपस्थापयति। तथा च यथा सत्यादिपदानां लक्षणया शुद्धबोधकत्वम्, एवमेव तत्त्वमसि इति वाक्ये अपि लक्षणया ईश्वरबोधकत्वं तत् इति पदस्य स्वीकर्तव्यम्। एवमेव यदि अन्येपि आक्षेपाः क्रियन्ते तेषाम् आक्षेपाणां समाधानं स्वयम् अस्माभिः कल्पनीयम्। अयं कश्चन मार्गः आचार्यैः प्रदर्शितः, एतेन मार्गेण अस्माभिः अग्रे गन्तव्यम्। पंक्तिं पठामि। महावाक्ये च तत्पदम् अनंत सत्यादिपदवत् अज्ञान अनुपहित चैतन्यस्य लक्षणया उपस्थापकम् इत्याद्याः अवान्तर भेदाः स्वयं ऊहनीयाः। एतावत् पर्यन्तं
बिंब प्रतिबिंबवादम आश्रित्य एकजीववादम आश्रित्य अवच्छेदवादम च आश्रित्य व्यवस्था उपपादिता इदं सर्वम् अध्यासबलादेव सिद्ध्यति इति च अस्माकं सिद्धम्। अत्र अस्माकं संशयः भवति, अनेके पक्षाः अनेकैः आचार्यैः कथम् उपपादिताः इति। तदेव ग्रन्थकाराः स्पष्टरूपेण निरूपयन्ति। क्रियायां विकल्पाः भवितुम् अर्हन्ति, सिद्धे वस्तुनि विकल्पः भवितुम् नार्हति इति लोके दृष्टम्। लौकिकम् उदाहरणम् आदौ कथयामि। अश्वेन गच्छति, रथेन वा गच्छति इति वाक्यम् उक्तम्। अनेन वाक्येन क्रिया काचित् बोध्यते। अत्र क्रियायां विकल्पाः भवितुम् अर्हन्ति। अश्वेन वा गन्तुं शक्नोति, रथेन वा गन्तुं शक्नोति। क्रियायां विकल्पाः भवितुम् अर्हन्ति इति कृत्वा तद् बोधकं यद् वाक्यं वर्तते तदपि प्रमाणं भवितुम् अर्हति। एवमेव अतिरात्रे षोडशिनं गृह्णाति, नातिरात्रे षोडशिनं गृह्णाति इति वैदिकम् उदाहरणम् अपि अत्र अनुसन्धेयम्। अतिरात्रे षोडशि ग्रहणम् उक्तमस्ति। अतिरात्रे षोडशिनं गृह्णाति इति वाक्येन षोडशि इति पात्रविशेषः, षोडशि ग्रहणम्। अनन्तरं नातिरात्रे षोडशिनं गृह्णाति, अतिरात्रे षोडशि ग्रहणं न करोति इति सामान्यः अर्थः। उभाभ्यां वाक्याभ्यां विरुद्धः अर्थः कथ्यते खलु इत्युक्ते कथ्यतां नाम, परन्तु सः पुरुषेण इतः परं क्रिया कर्तव्या अस्ति पुरुषेण। अतः उभयोः अपि वाक्ययोः प्रामाण्यं भवितुमर्हति, परन्तु सिद्धे वस्तुनि विकल्पाः भवितुं नार्हन्ति। वस्तु एतादृशम् अपि तादृशम् अपि इति तावत् विरुद्धम् एव। पुरतः घटः अस्ति, पुरतः विद्यमानः पदार्थः घटः अपि पटः अपि इति विकल्पः भवितुं नार्हति। वस्तुनि विकल्पाः न सम्भवन्ति इति कृत्वा विकल्पाः यदि वाक्येन अथवा वाक्यैः उच्यन्ते तर्हि एकं वाक्यम् अवश्यं प्रमाणं भवति, अपरं वाक्यम् अवश्यम् अप्रमाणं भवति। अहं वदामि पुरतः विद्यमानः पदार्थः घटः अपि पटः अपि इति। घटः भवितुमर्हति अथवा पटः भवितुमर्हति इति स्थितिः। तर्हि एकं वाक्यम् अप्रामाणिकं भवति, अपरं वाक्यं प्रामाणिकं भवति इति स्थितिः। एवं वस्तुनि विकल्पाः न भवन्ति इति स्थिते प्रकृते जीवेश्वर व्यवस्था या वर्तते सा अनेक मतम् आश्रित्य अनेकधा उपपादिता। कथं शक्यते प्रामाणिकम् इति वक्तुं? किमर्थं? जीवेश्वर, जीवः नाम प्रतिबिम्बः इति कश्चिदाचार्यः कथयति, बिम्बस्थानीयः इति अपरः कश्चिदाचार्यः कथयति। एतयोः मध्ये किम अत्र उपादेयं, किम अत्र त्याज्यं? वस्तुनि विकल्पास्तु न सम्भवन्ति खलु इति आक्षेपः। तत्र पङ्क्तिपठनं क्रियते। ननु वस्तुनि विकल्प असम्भवात् कथं विरुद्धमत प्रामाण्यं? विरुद्ध मतानि वर्तन्ते, तेषु प्रामाण्यं कथं भवितुमर्हति? यथा विरुद्धवाक्येषु प्रामाण्यं नास्ति तद्वत्। तस्मात् किमत्र हेयं, किम् उपादेयम् इति चेत् किं विवरणाचार्याणां पक्षः स्वीकर्तव्यः, किं भामतीकाराणां पक्षः स्वीकर्तव्यः इति प्रश्नः क्रियते। इति चेत् न कः एवमाह। भोः, वस्तुनि विकल्पाः न सम्भवन्ति इति यदुक्तं तत् कथं? वस्तुनि विकल्पाः अवश्यं सम्भवन्ति। कथं विकल्पाः? दृष्टः वा? हाँ, पुरतः कश्चित् पदार्थः वर्तते, तत्र अहं विकल्पम् अनुभवामि। कथं विकल्पम् अनुभवामि? स्थाणुर्वा, पुरुषो वा,
राक्षसो वा इत्यादि रूपेण विकल्पम् अनुभवाम्येव। तथा च वस्तुनि विकल्पाः न सम्भवन्ति इति कथम्? अवश्यं सम्भवति एव खलु इति पङ्क्तिः तः एव माह वस्तुनि विकल्पः न सम्भवति इति स्थाणुर्वा पुरुषो वा राक्षसो वा इत्यादि विकल्पस्य वस्तुनि अपि दर्शनात्। इतः परं गूढाभिसन्धि यः पूर्वपक्षी सः स्वाभिप्रायम् उद्घाटयति। भोः सः या कल्पना अस्ति पुरुषो वा स्थाणुर्वा इत्यादि कल्पना सा तु अतात्विकी खलु, वास्तविकी न। अतः तत्र विकल्पाः भवन्तु, क्लेशो नास्ति। परन्तु जीवेश्वर व्यवस्था तु शास्त्रीय। शास्त्रीय व्यवस्थायां कथं विकल्पाः सम्भवन्ति इति। अत्र अन्यदपि अनुसन्धेयम्। स्थाणुर्वा पुरुषो वा राक्षसो वा इति स्थले अपि सर्वं प्रामाणिकं न। यत्किञ्चित् एकमेव खलु सत्यं भवति, अन्यत् सर्वं तु असत्यं भवति। एवमेव प्रकृते अपि एकं यत्किञ्चित् मतं समीचीनम् अन्यत् मतम् असमीचीनम् इति तु आयाति इत्यपि प्रश्नः। पुनश्च शास्त्रं तत्त्वम् उपदेष्टुम् आरब्धं वर्तते। तत्र यत् उच्यते तत् प्रमाणम् इति वा तत् प्रामाणिकम् इति वा मुमुक्षुभिः निश्चीयते। एवं सति शास्त्रेण विरुद्धः अर्थः कथं कथ्यते? एकत्र ईश्वरः उपादानम् इति, अपरत्र जीवः उपादानम् इति विरुद्धः अर्थः कथं कथ्यते इति। पंक्तिं पठामि, पश्यन्तु। स्थाणुर्वा पुरुषो वा राक्षसो वा इत्यादि विकल्पस्य वस्तुनि अपि दर्शनात्। अतात्विकी सा कल्पना पुरुषबुद्धि प्रभवा, पुरुषबुद्धिजन्या इत्यर्थः। पुरुषबुद्धिप्रभवा इयं तु शास्त्रीय जीवेश्वर विभागादि व्यवस्था इति चेत् इतः परम् इदं वाक्यं श्रुत्वा उपहासं करोति ग्रन्थकारः। नूनम् अतिमेधावी भवान्, अवश्यं भवान् अतिमेधावी अस्ति इति उपहासं करोति। उपहासस्य कारणं किम् इत्युक्ते शास्त्रं किं प्राधान्येन प्रतिपादयितुम् इच्छति, शास्त्रं किं प्राधान्येन प्रतिपादयितुं न इच्छति इति अविज्ञाय सः एतादृशं वाक्यम् उक्तवान् अस्ति। अतात्विकी कल्पना तात्विकी कल्पना इत्यादिकम् उक्तवान् अस्ति। वस्तुतस्तु एवं नास्ति इति वदति। किं तत्र या अस्माभिः इदानीं कल्पिता प्रक्रिया वर्तते सा किं तात्विकी? वस्तुतः तात्विकी एव न। तात्विकं वस्तु एकमेव अद्वितीयं वस्तु। तद्विहाय इदानीम् अस्माभिः या प्रक्रिया कल्पिता अस्ति सा तु अतात्विकी एव। अतात्विकी इति कृत्वा विकल्पाः भवितुम् अर्हन्ति एव। अत्र निरूपणम् एवं कर्तव्यम् अस्ति। अद्वितीयं ब्रह्म शास्त्रस्य विषयः। तत्तत्त्वं बोधयितुम् एव शास्त्रस्य आरम्भः जातः अस्ति। तर्हि शास्त्रस्य फलम् अद्वितीय तत्त्वज्ञानम् इति सिद्धं भवति। तत् उपदेष्टुम् एव शास्त्रम् आरब्धम् इति कृत्वा तत् प्रधानम्। प्रधानस्य सन्निधौ पठितं यत् फलरहितं तत् प्रधानस्य अंगं भवति इति शास्त्रे पूर्वमीमांसा शास्त्रे दृष्टम् अस्ति। उदाहरणं कथयामि। प्रयाजादयः यागाः वर्तन्ते, तेषां फलं साक्षात् न निर्दिष्टं वर्तते। ज्योतिष्टोमः यागः वर्तते, सः फलवान् यागः, तस्य फलं च निर्दिष्टं वर्तते। तत्सन्निधौ पठितः यः प्रयाजादिः सः ज्योतिष्टोमस्य अंगं भवति इति शास्त्रे स्वीकृतमस्ति। एवमेव प्रकृते अपि शुद्धं चैतन्यम् एकम् अद्वितीयं बोधयितुं शास्त्रस्य आरम्भः जातः अस्ति। तदेव प्रधानं वर्तते।
तत्सन्निधौ पठितानि यानि मतानि वर्तन्ते तानि मतानि तावत् प्रधानभूतानि न, किन्तु अद्वितीय वस्तु समर्पणार्थम् एव आरब्धानि सन्ति। यद्यपि केनचित् आचार्येण उक्तः मार्गः कदाचित् असत्यः एव स्यात्, तथापि तेन मार्गेण सत्यम् आत्मतत्त्वं बुध्यते एव इति कृत्वा सः मार्गः अवश्यम् आश्रीयते अस्माभिः। कश्चित् आचार्यः यत्किञ्चित् मतम् उपस्थापयति, तद्विरुद्धं मतम् आचार्यः कदाचित् उपस्थापयति, तदस्माभिः नास्ति इति न उच्यते। परन्तु शिष्यस्य बुद्धिं पर्यालोच्य शास्त्रं वा गुरुः वा अन्यथा अन्यथा प्रक्रियायाः निरूपणं करोति। यदि शिष्यस्य एकजीववादे अभिरुचिः अस्ति तर्हि एकजीववादं पुरस्कृत्य शास्त्रं निरूपयति, तथा च तत्त्वज्ञानं प्राप्यते। कस्यचित् अवच्छेदवादे अभिरुचिः अस्ति, तं वादमाश्रित्य श्रुतिः निरूपणं करोति। कस्यचित् बिम्बप्रतिबिम्बवादे इच्छा अस्ति तर्हि तद्मतम् आश्रित्य श्रुतिः निरूपणं करोति। तथा च इयं या कल्पना वर्तते सापि कल्पना अतात्विकी एव। अतात्विकी इति कृत्वा शास्त्रेण निरूप्यते चेदपि अन्यत् नाम बहुप्रकारेण निरूप्यते चेदपि अप्रामाण्यं नैव शङ्कनीयम्। पंक्तिं पठन् इतः परं पंक्तियोजनं करोमि। नूनम् अतिमेधावी भवान् अद्वितीयात्मतत्त्वं हि प्रधानं फलवत्वात् अज्ञातत्वाच्च प्रमेयं शास्त्रस्य विषयः कः? अद्वितीय आत्मतत्त्वम् एव विषयः। किमर्थं? तदेव फलम् इति कृत्वा, तदेव अज्ञातम् इति कृत्वा। जीवेश्वर विभागादि कल्पनास्तु पुरुषबुद्धिप्रभवाः अपि शास्त्रेण अनूद्यन्ते। पुरुषबुद्धिप्रभवाः पुरुषबुद्धिजन्याः एव शास्त्रेण अनूद्यन्ते। किमर्थं? तत्त्वज्ञानोपयोगित्वात्। तत्त्वज्ञानोपयोगिनः ते अंशाः, अतः अनूद्यन्ते। फलवत्सन्निधौ अपलं तदङ्गम् इति न्यायात्। अत्र एकः प्रश्नः कर्तव्यः अस्ति, संगतिं योजयामि। भ्रमसिद्धः अर्थः यः वर्तते सः अर्थः कथं शास्त्रेण उच्यते, कथं वेदेन उच्यते? यत् सत्यं वर्तते तदेव वक्तव्यं खलु। भ्रमसिद्धः अर्थः कथं शास्त्रेण उच्यते इति तत्र इदं समाधानं वक्तव्यं। पूर्वमीमांसकैः तावत् बहुषु स्थलेषु निरूपितमस्ति, उद्देश्यांशेन प्रामाण्यं नास्ति, विधेयांशेन प्रामाण्यम् इति। कः अभिप्रायः इत्युक्ते, यः अयं स्थाणुः सः पुमान् इति एकं वाक्यं वर्तते। यः अयं स्थाणुः इति उद्देश्यांशः, पुंस्त्वं विधेयम्। इदानीं यः अयं स्थाणुः इति वाक्यम् इति अंशम् आदाय वाक्यं प्रमाणं वा न वा इत्युक्ते प्रमाणं न। किमर्थं? सः स्थाणुः न इति कृत्वा। ततः अनन्तरं पुंस्त्वं विधीयमानमस्ति, तमंशमादाय तु प्रामाण्यं वक्तुं शक्नुमः। तथा च उद्देश्यांशमादाय प्रामाण्यं नास्ति, विधेयांशमादाय एव प्रामाण्यम्। उद्देश्यांशः अनूद्यते शास्त्रेण। एवमेव यः अर्थः लोके सिद्धः अस्ति सः अर्थः शास्त्रेण अनूद्यते। यथा वायुः शीघ्रगामिनी देवता इति वदति, वायुर्वैक्षेपिष्टा देवता इति इदम् अनूद्यते। एवमेव भ्रमसिद्धः अपि अर्थः शास्त्रेण अनूद्यते। किमर्थं? तत्त्वज्ञानार्थम् अनूद्यते। स्वप्नादि स्थलम् आदाय वयं यदा चिन्तयामः तदा वेदवाक्यं पठामः एव। न रथाः रथयोगाः पन्थानो भवन्ति इत्यादि वेदवाक्यं पठामः एव। तथा च भ्रमसिद्धः अर्थः शास्त्रेण अनूद्यते।
अनूद्यते इति एतावन्मात्रेण शास्त्रस्य अप्रामाण्यं तु नैव शङ्कनीयम् भ्रमसिद्धस्यापि श्रुत्या अनुवादसम्भवात् एतेन द्वैतज्ञानेन अद्वैतज्ञानस्य बाधः निरस्तः इति इमम् अंशं पुनः पर्यालोचयामः।